ఓం అసదేవ్యాథర్వశీర్షం ఓం సర్వే వై దేవా దేవీముపతస్తు కాశిత్వం మహాదేవితి సాబ్రబ్రీత్ అహం బ్రహ్మస్వరూపిణి మతః ప్రకృతి పురుషాత్మక జగత శూన్యంచ శూన్యంచ అహమానందనందౌ అహం విజ్ఞాన విజ్ఞాని అహం బ్రహ్మ బ్రహ్మణి వేదితవ్యే అహం పంచభూతాన్య పంచభూతాని అహమఖిలం జగత్ వేదోహం వేదోహం విద్యాహం విద్యాహం అజానమజానహం అతశ్చోతకతిర్జగజాహం అహం రుద్రేర్భేర్వసువశ్చరామి అహం మాదిత్తిరుత్త విశ్వదేవైః అహం మిత్రా వరుణో బాబుభో విభరమి అహమింద్రాగ్ని అహమైశ్వనా బుభో అహం సోమం తృష్టారం కుశణం భగం దదామి అహం విష్ణు మురుక్రమం బ్రహ్మాణమూత ప్రజాపతిం దదామి అహం దదామి ద్రవిణం హవిస్మతే సుప్రాభ్యే యజమానాయ స్వన్వతే అహం రాష్ట్రి సంగమని వసునం చికితూసి ప్రథమా జజ్ఞానాం అహం సువేపతరమర్షమృద్ధం నజోనీరపసంత సముద్రే జ ఏవ వేద సదైవిం సంపదమాప్నోతి ते देवा अब्रवृन्नम देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियतः प्रणतः स्मतां तमाग्निवर्णं तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टं दुर्गं देवीं शरणं प्रपद्यामहे सूरार्णयसैत्री ते नमः देवीं माजमजयनन्तदेवस्त्वा विश्वरूपाः पशवो वदन्ति सा निमन्द्रे समूर्जं दुहाना धेनुर्वागस्पानुपसृष्टततो कालरात्रिं ब्रह्मसुतां वैष्णवी स्कन्दमातरं सरस्वतीं मदिति दक्षदूहितरं पवनमाम पवनं शिवं महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदित्यहजरणीष्टदक्षजा दुहिता तव तं देव अन्वजायन्त भद्रा अमृतबन्धवः कामजुनिः कमला वज्रपाणिर्कुहा हसा मातरिस्वाभमिन्द्रः पुनर्गुह्यः सकला मायया च पूरचैषा विश्वमाता दिविद्युम् एषात्मशक्तिः एषा विश्वमोहिनी पाशङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या ज एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातरस्मन् पाहि सर्वतः सैषाष्टौ वसवः सैषा एकादश रुद्राः सैषा द्वादशदित्याः सैषा विश्वदेवा सोमुपा असमुपाश्च सैषा जातुधाना असुरा रक्ष्यन्सि पिशाचा जख्या सिद्धाः सैषा सत्वरजस्तमंसे सैषा ब्रह्म विष्णु रुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्र ज्योतिंसि कालकष्टादि कालरूपिणी तामहं प्रणमो नित्यं पापहारिणीं देवी भुक्तिमुक्तिप्रदायिनीं अनन्ताव्ययं शुद्धं शरण्यं शिवदं शिवां बियदेकार संयुक्तं भित्रिहोत्र समन्वितं अर्धेन्दोलसितं देव्या बीजं सर्वार्थसाधकम् एवमेख्यखरं ब्रह्म जतयः शुद्धचेतसः दायन्ति परमानन्दमया ज्ञानं मुराशयः वाङ्माय ब्रह्मस्तु यस्मात् षष्ठवक्त्रसमन्वितं सूर्यवामस्तोत्रबिन्दु संयुक्तष्टा तृतीयकः नारायणेन सम्रीसु वायुस्साधरजुक्ततः बीजेन वर्णकुन्नः सन्महानन्ददायकः उत्पुण्डरीकमध्यस्थं प्रातसूर्यसमप्रभां पाशङ्कुशधरं सौम्यं वरदा भक्तहस्तकं त्रिनेत्रं रक्तवसनं भक्तकामोदुगं भजे नमामि तं महादेवी महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्माद्विच्युते अज्ञेया जस्या अन्तो न लभ्यते तस्माद्विच्यते अनन्ता जस्या लक्ष्यं नोपलक्ष्यते तस्माद्विच्यते अलक्ष्यां जस्या जननं नोपलभ्यते तस्माद्विच्यते अजा एकैव सर्वत्र वर्तते तस्माद्विच्यते एका एकैव विश्वरूपिणी तस्माद्विच्यते नैका अतएभ्योच्यते अज्ञेयानन्ता लक्ष्यजैका नैकेति मन्त्रणं मातृका देवी सप्तानं ज्ञानरूपिणी ज्ञाननं जनमया चेतं शून्यनं शून्यशाखिणी जस्याः परतरं नास्ति सैव दुर्गा प्रकीर्तिता तां दुर्गं दुर्गमं देवी दुराचार विघातिनीं नमामि भवभीतोऽहं संसारनवतारिणीम् ईदमथर्वशीर्षजोधीते स पञ्चाथर्वशीर्षजपफलमाप्नोति ईदमथर्वशीर्षं गत्वा ज्योतिं स्थापयति शतलक्षं प्रजापत्यापि सर्चं सिन्धिं न विन्दति शतमष्टोत्तरं चास्य पूर्वसृज्या विधिस्मृतः दशवारं पठेद्यस्तु सद्यः
पापे प्रमुच्यते महादुर्गाणि तरति महादेव्यः प्रसादतः सायमधियायनु दिवसकृतं पापं नाशयति प्रातरादियायनु रात्रिकृतं पापं नाशयति सायं प्रातः अपापो भवति निशिथे तुरीय सन्ध्याय जप्तं भक्सिद्धिर्भवति नूतनायं प्रतिमयं जपत्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायं जपत्वा प्राणां प्रतिष्ठा भवति भौमासिन महादेवी सन्निधौ जपत्वा महामृत्युं तरति सः महामृत्युं तरति ज एवं वेद।